ममोपात्त समस्त दुरिदक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थं शुभे शोभने मुहूर्ते अद्य ब्रह्मण द्वितीयपरार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरो दक्षिणे पार्श्वे सहाब्दे अस्मिन् वर्धमाने व्यावहारिके प्रभवादिषष्टिसंवत्सराणां मध्ये कुरोधिनाम संवत्सरे उत्तरायणे वसन्तऋतौ वैशाखमासे शुक्लपक्षे प्रथमतिथौ शुक्रवासरयुक्तायां मृगशीर्षनक्षत्रयुक्तायां शुभयोगे शुभकरणे विशेषेण विशिष्टायाम् अस्यां शुभतिथौ श्रीनारायणप्रीत्यर्थम् अस्माकं सहकुटुम्बानां क्षेम धैर्य वीर्य विजय आयुरारोग्य अष्ट ऐश्वर्य अभिवृद्ध्यर्थं समस्तमङ्गलावाप्यर्थं समस्तदुरितोपशान्त्यर्थं धर्मार्थकाममोक्षचतुर्विध पुरुषार्थसिद्ध्यर्थं यावच्छक्तिध्यान आवाहनादि पूजां करिष्ये।